दशकं 41 पूतना देहदाहः। व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गतस्त्वाम् निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्ताः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरे तकुटारकृत्तम् त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः शङ्कामधादागरवत् किमेषः किं चान्दनो गौल्कुलवोऽथ वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लभतल्लजेभ्यः त्वं पूतनामातनुथा सुगन्धीम् चित्रं पिशाच्यान हतः कुमारः श्चित्रं पुरैवा कतिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेन्यमाङ्क्षीत् दिने दिने प्रतिवृद्धलक्ष्मी अक्षीणमाङ्गल्यशतो व्रजोऽयं भवन्निवासादैवासुदेव प्रमोदसान्द्र परितो विरेजे गृहेषु ते कोमलरूपहासमितकथा सङ्कुलिता कमन्यः कृत्येषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्य पाणि त्वयीश किं किं न कृतं वधूभिः भवत्तुपस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालम्बिलोलं बतुलामलासीः निपाययन्ती स्तनमङ्कगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कथमां न भेजे सतादृश पाहि हरे गदान्माम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते। दशकं 42 शकटासुरनिग्रहः। कदापि जन्मर्क्षदिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुराः महानसत्वां सविदे निधाय सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालक प्रभीतिसङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्राविभवत्समीपतः परिस्फुटद्दारुचटच्चटारवः ततस्तदा कर्णनसम्भ्रमश्रमा प्रकम्पि वक्षो झवरा व्रजाङ्गनाः भवन्तमन्तर्ददृशुः समन्ततः विनिष्पितत्तारुणदारुमध्यगम् शिशोरहो किमभूदिति द्रुतं प्रदाव्यनन्द पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलार्द्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयो विसङ्कटं यच्चकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिता स्वनासिका दत्तकरा स्वदीक्षकाः कुमारकस्यास्य पयोधरार्तिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगाद् इतीशते पालकबालका जगुः धिया तदा किञ्चिदजानताभिदं कुमारकाणाम् अतिदुर्घटं वचः भगवत्प्रभावा विदुरैरितीरितं मनागिवां शङ्क्यत दृष्टपूतनैः प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौनुकरौ विरोजितौ इति प्रसर्पत्करुणातरङ्गिता त्वदङ्गमापस्पृशुरङ्गनाजनाः अये सुतं देहि जगत्पते कृपा तरङ्गपातात् परिपादमद्य इति स्म संगृह्य पिता त्वदङ्गकं मुहुर्मुहुः श्लिष्यति जातकण्टकः
अनुनिलीन किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टुममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवम् प्रपूजितैस्तत्र ततो द्विजातिभिः विशेषतो लम्बितमङ्गलाशिषः रजं निजैर्बाल्यरसै विमोहयन् मरुत्पुराधीशरुजां जहीहि मे। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 43 तृणावर्तवदः। त्वामेकदा गुरुमरुत्पुरनाथवोढुं गाढाधिरूढगरिमाणमपारयन्ति माता निधाय शयने किमिदं बतेति ध्यायन्त्यचेष्टत गृहेषु निविष्टशङ्कां तावत्विदूरमुपकर्णितघोरघोष व्याजृम्बिपांसु पटली परिपूरिताशः वाक्यावपुस्स किल दैत्यवरस्त्रिणाव ताख्यो जहार जनमानसहारिणं त्वाम् उत्तामपांसु तिमिरागतदृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्त माता भवन्तमविलोक्य वृषं रुरोद तावत् सदा नववरोऽपि च दीनमूर्तिः भामत्कवारपरिधारणलोनवेगः सङ्कोचमाप तदनुक्षतपांसु घोषे घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णनवशादुपगम्य गेहं क्रन्दस्तु नन्दमुखगोपकुलेषु दीनः त्वां दानवस्त्व किल मुक्तिकरं मुमुक्षुः त्वय्यप्रमुञ्चति प्रपातवियत्प्रदेशात् रोदाकुलास्तदनु गोपगणा बहिष्ठ पाषाणपृष्ठभुवि देहमतिस्तविष्टम् प्रैक्षन्त हन्त निपतन्तममुष्य वक्षसि अक्षीणमेव च भवन्तमलं हसन्तम् ग्रावप्रपातपरिपिष्ट गरिष्ठदेह भ्रष्टासु दुष्टदनुजोपरिधृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेत्य गोपाददुर्गिरिवरादिवनीलरत्नम् एकैकमाशु परिगृह्य निकामनन्द नन्दादिगोपपरिरप्तविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तम् भूयोऽपि किं न कृणुम प्रणतातिहारी गोविन्द एव परिपालयतात्सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्पार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं धनुजमेव मयि प्रदुन्वन् वातोद्भवान् मम गदान् किमु नो धुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्तये त्वाम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 44 नामकरणम्। गूढं वसुदेव गिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्त्वो गर्गमुनिः त्वद्गृहं विभो गतवान् नन्दोतनन्दितात्मा बृन्दिष्टं मानयन्नमो यमीनाम् मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विदातुमुत्सुकधी यदुवंशाचार्यत्वा सुनिभृताम् इदमार्य कार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनान्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो कृषिदातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपत्
जगदगकर्षित्वं वा कथय ऋषिः कृष्णनाम ते व्यतनोत् अन्याश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगतत्वामप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकै पुनः शोकैः रुह्यति यसतु नश्येद् इत्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यति बहुतर दैत्यान्नेष्यति निजबन्धुलोकम् अमलपदम् श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरुचे अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठत्वम् हरिरेवेत्यनभिलपन् इत्यादि त्वामवर्णयत् स मुनिः गर्गेत निर्गतेऽस्मिन्नन्दितनन्दादिनन्द्यमानस्त्वं मद्गतमद्भुतकर्णो निर्गमय श्रीमरुत्पुराधीश गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 45 बाललीला। अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जमुञ्जीरशिञ्जा श्रवणकुतुकबाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तौ उन्मिषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्त व्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौगे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विददाते कौतुकं वासुदेव द्रुतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमतजननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरप्तौ द्राग्युवां चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमतियशोदा स्तन्यदा धन्यधन्या कपटपशुपमध्ये मुक्तहासाङ्कुरं ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जघर्ष तदनुचरणचारी दारकै साकमारात् निलयततिषु खेलन् बालचापल्यशाली भवनशुकबिडालान् वत्सकांश्चानुदावन् कथमपि कृतहासैः गोपकैवारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्राः तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवतिलोकैः अर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यपिबस्त्वम् ममु खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे इति विहितमति किं देवसन्त्यज्ययाञ्चां दधिघृतमहरस्त्वं चारुणा चोरणेन
तव दधिघृतमोषे घोषयोषा जनानाम् अपजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यदास्त्वं सममशमय रोगान् वातगेहादिनाथ शाखाग्रेत विदुं विलोक्य पुलमित्यम्बा च तातम् सम्प्रात्यार्थ तदा तदीयवचसा प्रोत्क्षिप्तबाहौ त्वयि चित्रं देव शशी सते करमगत् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिताखिल वपु प्रागाविराट्रूपताम् किं बतेदमिति सम्भ्रमभाजमेनं ब्रह्मार्णवीक्षणममुं परिमज्यतातम् मायां पुनस्तनयमोहमयीं वितन्वः आनन्दजिन्मय जगन्मय पाहि रोगात् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।